आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च
राहवे केतवे नमः आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रस्य निभ्यश्च राहवे केतवे नमः।